वन्दे मातरम् वन्दे मातरम् सुजला सुफला मलयज शीतला शस्यश्यामला मातरम् वन्दे तत्रादौ कार्यक्रमस्य प्रारम्भे मङ्गलाचरणं शतवारं प्रणमामस्त्वां वीणाधरे नमामस्त्वां वीणाधरे नमामस्त्वां। संस्कृत वीक, वर्ल्ड संस्कृत वीक सेलिब्रेशन, संस्कृत विश्व संस्कृत वासरस्य आचरणं अस्माभिः सर्वैरपि कर्तव्यं. Let us all together celebrate this Sanskrit week, World Sanskrit week. That was the intention, and the initiation was done by our own beloved friend, Dr. Bipin Kumar Jha. Now, I deem it a pleasure in inviting Dr. Bipin Kumar Jha to welcome the guests and gathering, as well to deliver the concept note of this World Sanskrit Week celebration. नमस्सभाभ्यः सभापतिभ्यश्च अद्यारभ्य सप्ताहपर्यन्तं प्रचार्यमाने अस्मिन् कार्यक्रमे भवतीनां च स्वागतं व्याहरामः। कार्येण शोधस्य सम्यक् रूपेण परिपालनं भवेत् इत्यस्मिन् सन्दर्भे चर्चा विमर्शः अभवत्।